नमस्कार मित्राणि शुभसन्ध्या। कॉन्ट्राक्ट हाईस्कूल टीचर विंशति द्वाविंशति निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते एव अद्यतनसत्रम् अस्ति। अद्य वयं षष्ठ मोक टेस्ट मध्ये चर्चां कुर्मः। पुनश्च संस्कृतभाषा मनोविज्ञानं पुनश्च शिक्षणपद्धति सम्पर्के केचन अत्यन्तमहत्त्वपूर्णप्रश्नानां सम्पर्के अपि आलोचनां कुर्मः। पूर्वमपि 50 अभ्यासं कृतवन्तः। तत्सर्वं वर्तते ऐ बटन् मध्ये, तद् गत्वा द्रष्टुम् अर्हन्ति एव। अद्य पुनश्च पश्यन्तु, भवन्तः अपि कियत् अङ्कान् आनयन्ति तदपि तत्र कामेण्ट् बाक्स् मध्ये अवश्यं सूचयन्तु। प्रारम्भं कुर्मः एव। गच्छामः प्रथमं प्रश्नं प्रति। अत्र षष्ठप्रश्नः अस्ति एव। क्रमाङ्कं त्यजतु, केवलं प्रश्नं पश्यन्तु। छात्राणां भाषादक्षतायाः परीक्षणं कर्तुं शिक्षिका एकं प्रश्नपत्रं प्रस्तौति। तस्मिन् सा प्रत्येकं पञ्चमं पदं प्रत्याहृत्य एकं परिच्छेदं ददाति। छात्रान् पञ्चमं तद् रिक्तस्थानं पूरयितुं छात्रान् निर्दिशति। एवं प्रकारः परीक्षाविधिः वर्तते। इत्युक्ते छात्राध्यापिका अथवा शिक्षिका किं करोति, तत्र छात्राणां भाषा दक्षतायाः परीक्षणं कर्तुं मापनं कर्तुम् एकस्य प्रश्नपत्रस्य आयोजनं करोति। तत्र सः किं करोति, अत्र प्रश्नपत्रं दर्शयामि, पश्यन्तु। अत्र प्रश्नपत्र अस्ति। संस्कृतपूरा भारतीयानां लोकप्रिय जनभाषा अस्पृश्लङ्। पुनश्च संस्कृतस्य ज्ञानात् एव सर्वभारतीयभाषाणां सम्यक् ज्ञानम् अनन्तरं पुनश्च शून्यस्थानम्। एवं प्रकारेण यद् सः एकस्य प्रश्नपत्रस्य अभ्यासं करोति, एतादृशं प्रश्नपत्रस्य नाम किम् उच्यते इति अत्र प्रश्नं करोति एव। एतादृशं प्रश्नपत्रं वर्तते एव क्लोज् टेस्ट् इत्युक्ते अत्र वक्तुं शक्नुमः एव, एतादृशस्य प्रश्नपत्रस्य नाम भवति क्लोज् टेस्ट्। यतोहि प्रश्नपत्रस्य आयोजनं करोति यथा रीडिङ्ग् कान्फरेन्स् अवबोधक पठनम् इति तु नास्ति, सः लेखितुमेव अत्र निर्देशं ददाति। यतोहि पूर्वमेव सः उक्तवान्, तस्मिन् सा प्रत्येकं पञ्चमं पदं प्रत्याहृत्य परिच्छेदं ददाति, रिक्तस्थानं पूरयितुं छात्रान् निर्दिशति। अतः पठनकौशलस्य विकासार्थं तु सः न पश्यति एव, अवबोधपूर्वकं पठनं सः कथं पठति, यतोहि तत्र तु लेखनाय, तत्र तु शून्यस्थानपूरणाय अस्ति निर्देशः। अतः प्रथमविकल्पः न भवति। द्वितीयविकल्पं पश्यन्तु, शब्दज्ञानपरीक्षा इति। शब्दज्ञानस्य परीक्षार्थं क्रॉसवर्ड गेम् इत्यादि चलति, न तु नाम रिक्तस्थानं पूरयितुं ददाति, अतः अयमपि न भवति। शून्यस्थानं पूरणम् इति। शून्यस्थानं पूरणम् इत्युक्ते यत्र कुत्रापि एकमेकम् अंशः अस्ति, डेस् नाम दशरथः नाम रामस्य, देशस्थाने वयं नृपस्य इति लेखितुं शक्नुमः एव। अतः एतादृशी व्यवस्था भवति। शून्यस्थान पूरणमपि नास्ति, तद्वर्तते एव क्लोज् परीक्षा इति, क्लोज् टेस्ट् एव वर्तते एव। छात्राणां भाषादक्षतायाः परीक्षणं कर्तुं यद् नाम एतादृशम् अनुच्छेदस्य व्यवस्थां करोति, तद् किम् उच्यते इत्युक्ते तद् भवति एव क्लोज् टेस्ट्। क्लोज् टेस्ट् सम्बन्धे भिन्नभिन्नप्रश्नाः भवितुम् अर्हन्ति। गत CST परीक्षामध्ये अपि एतादृशप्रश्नः आसीत् एव। परवर्ती प्रश्नं पश्यन्तु। प्रश्नस्य क्रमिकसंख्या 26 वर्तते। वर्गप्रहेलिका इत्युक्ते क्रॉसवर्ड क्रीडा वर्धयति श्रवणकौशलं, लेखनकौशलं, शब्दज्ञानं, साहित्यिकार्थं। समीचीनम् उत्तरं ते जानन्ति, वक्तुम् अर्हन्ति एव। क्रॉसवर्ड इत्युक्ते वर्गप्रहेलिका क्रीडा कीदृशी, एकवारं पश्यन्तु एव। एतद् वर्तते अस्माकं क्रॉसवर्ड अथवा क्षम्यतां वर्गप्रहेलिका एव भवति। वर्गक्रीडा एव आगच्छति, वर्गप्रहेलिका एव भवति। एतादृशस्य क्रीडायाः नाम अनेन किं भवति अथवा अनेन कः लाभः भवति इत्युक्ते छात्राणां शब्दज्ञानं वृद्धिः भवति। अहं स्वयमपि एतादृशी क्रीडा कक्षासु कारयामि। अत्र भवन्तः द्रष्टुम् अर्हन्ति, अत्र बहवः शब्दाः सन्ति, इतः चित्वा लेखनीयम् अस्ति एव। नयति एकः शब्दः भवति एव, क्रियापदः। पुनश्च इतोपि बसति एतदेकम् अभवत् एव, ददाति एतदेकं भवत्। एतादृशी क्रीडा यदा वयं कक्षासु चालयामः, तदा तादृशी क्रीडायाः नाम किं भवति पश्यामः चेत् अत्र सम्यक् विकल्पः भवति एव। वर्गे प्रहेलिका क्रीडा वर्धयति छात्राणां शब्दज्ञानमेव। अत्र छात्रः शब्दस्य अन्वेषणं करोति। भवन्तः अपि अत्र भागं ग्रहीतुम् अर्हन्ति। अत्र बहवः एतादृशाः सन्ति एव। तरति इति एकम् अभवत् एव। इदानीं छात्राः अन्वेषणं कुर्वन्ति एकमेकं शब्दं, तथा वितरति इति एकम् अभवत् एव। शक्नोति इति अभवत् एव। त्यजति इति अभवत् एव। कथनस्य अभिप्रायेण छात्राणां विकासः भवति। कस्य विकासः इत्युक्ते विकासः भवति शब्दज्ञानस्य एव। परवर्ती प्रश्नं पश्यन्तु। अत्र प्रथमः प्रश्नः अस्ति एव।
मातृभाषा आधारितः बहुभाषावादः नाम किम्? मातृभाषा आधारः अस्ति, तत्र बह्व्यः भाषाः सन्ति, तादृशी नाम पठनस्य व्यवस्थायाः नाम किमस्ति? केवलं मातृभाषायाः अधिगमः, मातृभाषामाध्यमेन अधिगमः, प्रथमं मातृभाषायाः अधिगमः, तदनन्तरम् अधिकानां भाषाणां योगः अथवा अनेकासां भाषाणां योगः, अथवा वैदेशिकभाषाणां मातृभाषारूपेण अध्ययनं। मातृभाषा आधारित बहुभाषावाद नाम किं? कदाचित् एतस्य उत्तरं पूर्वं शुद्धम् उक्तवान् इति चिन्तयामि। अत्र सम्यक् विकल्पः इति पश्यामः चेत् अत्र समुचितविकल्पः भवति। मातृभाषा आधारितः बहुभाषावादः नाम भवति प्रथमं मातृभाषया अधिगमः एव न ग्रहणं। प्रारम्भिकसमये मातृभाषा अधिगमः भवति, तदनन्तरम् अधिकानां भाषाणां योगं तत्र भवति। मातृभाषा आधारः अस्ति बहुभाषाणाम्, इत्युक्ते प्रारम्भिकसमये मातृभाषायाः ज्ञानं, तदुपरान्ते एव अन्यभाषाणां ज्ञानम् आवश्यकं भवति एव। अतः सम्यक् विकल्पः अत्र तृतीयविकल्पः भवति। प्रथमं मातृभाषायाः ज्ञानं, तदनन्तरमेव अधिकानां भाषाणां योगः अन्यभाषाणां सहायताद्वारा भवितुम् अर्हति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। विद्यालय भाषा शिक्षा नीति ज्ञायते। विद्यालयस्य का शिक्षा नीति प्रचलति एव? बहुभाषी शिक्षा, शिक्षायां भाषा इति, मातृभाषा आधारितः बहुभाषावाद इति, त्रिभाषासूत्रमिति। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव त्रिभाषासूत्रम् इति। यतोहि त्रिभाषासूत्रमेव विद्यालयशिक्षानीत्याः एव नियमः अस्ति। कुतः कियत्पर्यन्तं त्रिभाषासूत्रं चलति? पञ्चमीतः अष्टमीपर्यन्तम् अनिवार्यरूपेण त्रिभाषासूत्रं पाठनीयम् इति तत्रापि उल्लिखितः अस्ति। NCA पुनश्च अस्माकं यत् नूतनशिक्षानीतिः अस्ति उभयत्र एवमेव लिखितमस्ति, पञ्चमीतः अष्टमीपर्यन्तं निश्चयेन त्रिभाषासूत्रं चालनीयं। तदुपरान्तं भवतः नाम राज्यसर्वकारस्य उपरि नाम वक्तुं शक्नुमः एव, राज्यसर्वकारस्य उपरि एव निर्भरं करोति, ते अग्रे चालयन्ति अथवा न चालयन्ति। अन्यथा पञ्चमीतः अष्टमीपर्यन्तम् अनिवार्यरूपेण त्रिभाषासूत्रं चालनीयमेव। अतः सम्यक् विकल्पः अस्ति चतुर्थविकल्पः त्रिभाषासूत्रम् इति। विद्यालयशिक्षानीतिः इत्युक्ते त्रिभाषासूत्रम् एव। समुच्चय भाषा उपागमः अस्ति। विद्यार्थिनां भाषाधिगमः भवति अक्षरध्वनीनाम् अनन्तरं शब्दानां, शब्दसमूहानां, वाक्यानां च ज्ञानेन इति अवधारणा। पुनश्च विद्यार्थीनां भाषाधिगमः भवति भाषिकखण्डेभ्यः, अनन्तरं ते वर्णानाम्, अक्षराणां च बोधं कुर्वन्ति इति अवधारणा। भाष्य अधिगमस्य आरम्भः भवति लघुतमेन एकेन वर्णमालायाः अक्षरेण इति अवधारणा। सर्वा भाषा समानमार्गेण एव अधिगम्यन्ते इति अवधारणा। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति एव? समुच्चय भाषा उपागमः अस्ति। समुच्चय भाषा उपागमः एकवारं प्रश्नमेव अवगच्छन्तु। सम्यक् रूपेण भाषायाः अध्ययनं, सम्यक् रूपेण भाषायाः ग्रहणम्, अधिगमः अथवा मार्गः इत्यपि वक्तुं शक्नुमः एव। समुच्चय भाषा उपागमः अस्ति किमेव? पश्यामः चेत् अत्र समुचितविकल्पः भवति विकल्पद्वितीयः एव। विद्यार्थीनां भाषाधिगमः भवति भाषिकखण्डेभ्यः। विद्यार्थीनां भाषिकखण्ड इत्युक्ते किम् अवगच्छन्तु एव? लघुबालाः भवन्ति, ते भाषां कथं जानन्ति? प्रारम्भिकसमये माता इति वक्तुं न शक्नुवन्ति। अतः प्रारम्भिकसमये किं वदन्ति? मा इति प्रारम्भिकसमये आ इति अथवा मा इति वदन्ति। अनन्तरं माता इति वक्तुं प्रारम्भं कुर्वन्ति। आङ्ग्लभाषामध्ये अधिकं दृश्यते एव। पापा इति वक्तुं न पारयन्ति, अतः प्रारम्भिकसमये पा इति वदन्ति। तदुपरान्ते ते वदन्ति पापा इति। कथनस्य अभिप्रायः एवम् अस्ति एव। भाषिकखण्डेभ्यः नाम विद्यार्थिनां भाषाधिगमः प्रारम्भः भवति भाषिकखण्डेभ्यः, अनन्तरं ते पुनश्च अक्षराणां बोधं भवन्ति एव। प्रारम्भिकसमये भाषिकखण्डान् पश्यन्ति, अनन्तरं वर्णमालां प्रति आगच्छन्ति, पुनश्च अक्षरं प्रति आगच्छन्ति। वर्णमाला अक्षरमध्येपि प्रभेदः अस्ति एव। एवं प्रकारेण भवति इति तत्र एक अवधारणा अस्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्थप्रश्नः अस्ति एव। भाषाधिगमार्थं कण्ठस्थीकरणस्य अङ्गरूपेण भाषाशिक्षणस्य कः उपागमः स्वीकरोति? भाषा अधिगमार्थं कण्ठस्थीकरणम् अङ्गरूपेण भाषाशिक्षणस्य कः उपागमः स्वीकरोति? संरचनात्मक उपागमः इत्युक्ते भाषां कण्ठस्थीकर्तुं कः उपागमः सहायतां करोति वा स्वीकरोति? व्याकरण अनुवादपद्धति, सम्प्रेषणात्मक उपागमः, सम्पूर्णशारीरिकप्रक्रिया। मित्राणि पश्यामः चेत् अत्र समुचितविकल्पः भवति एव व्याकरण अनुवादपद्धतिः इति। कथम् इति पश्यन्तु एकवारं। भाषा अधिगमार्थं भाषां भवन्तः किं कुर्वन्ति? अधिगमं कर्तुम् इच्छन्ति। इदानीम् अहं यद् वदामि तद् भवतां सर्वेषाम् अधिगमं भवति इति चिन्तयामि एव।
अनन्तरं तथापि भवन्तः किं कुर्वन्ति, प्रश्नोत्तराणि खातिकासु लिखन्ति एव, अनेन भवतः भाषा अधिगमः अभवत् एव। किन्तु पश्यामः विषय अधिगमः, यथा PG मध्ये B.एड् मध्ये वयम् आसं तदा वयं किं कृतवन्तः नाम, अथवा +2 +3 मध्ये वयं किं कृतवन्तः, व्याकरणस्य सूत्रस्य रटनम् आवश्यकम् अस्ति। अतः किं कृतवन्तः, तदा तु अस्माकं मुख्य भाषा न आसीत् एव संस्कृतभाषा, अतः वयं किं कृतः तत्र सम्पूर्णरूपेण लाङ्ग् क्वश्चन् भवतु अथवा सरलार्थं भवतु एतत् सर्वं रटनं कृतवन्तः एव। केनचित् नाम केषाञ्चित् अपि कवीनामपि सम्पूर्णं कविताम् अथवा पद्यं मङ्गलाचरणमपि रटनं कृतवन्तः। एतादृशी प्रक्रिया किम् अस्ति एव व्याकरण अनुवादपद्धतिः इति। व्याकरण अनुवादपद्धतिमध्ये किं भवति, भाषा तु अधिगमः भवति, भाषां तु वयं जानीमः एव, अस्माकं बोधनं तु भवति एव, किन्तु तत्र सम्पूर्णविषयमेव रटनस्य आवश्यकता भवति एव। अतः व्याकरण अनुवादपद्धतिः एव अत्र सम्यक् भवति एव। परवर्ती प्रश्नं पश्यामः। काव्ये एका भाषाशिक्षिका अस्ति, स विषयानुगुणं शब्दानाम् आहरणं कर्तुं तेषां सहगामी शब्दानां च आहरणं कर्तुं छात्रान् निर्दिशति। एषा योजना अथवा पद्धतिः ज्ञायते। काव्ये एका का अस्ति, भाषाशिक्षिका अस्ति, स विषयानाम् अनुगुणं शब्दानाम् आहरणं कर्तुं तेषां सहगामी शब्दानां च आहरणं कर्तुं छात्रान् निर्दिशति। पुनश्च एतादृशी पद्धतिः का उच्यते इति प्रश्नं करोति एव। विन्यास इति शब्दजालः इति शब्दक्रीडा इति पुनश्च शब्दनिर्माणम् इति। प्रारम्भिकसमये सा किं कृतवती, शब्दानाम् आहरणं कर्तुं सहगामी शब्दानाम् आहरणं कर्तुं छात्रान् निर्देशं दत्तवती। इत्युक्ते प्रारम्भिकसमये एकं शब्दं सा उक्तवती एव। शब्दः अस्ति इदानीं नीरः इति। नीरः इति शब्दस्य अर्थं बोधयितुं सः किं करोति, नीरः इति शब्दस्य अर्थं बोधयितुम् एकं वाक्यं वदति एव। जलं मधुरम् अस्ति, क्षम्यतां जलस्य तु स्वादमेव नास्ति एव। जलम् अस्ति जीवनम्, अनन्तरं पुनश्च नीरः अस्ति जीवनम्। अनेन किं भवति, छात्राः तत्र अर्थस्य शब्दस्य अर्थं ज्ञातुं पारयन्ति एव। अतः एतादृशी प्रक्रिया वर्तते एव। विन्यासः इति एव सम्यक् विकल्पः अत्र भवति, विन्यासः इति एव शब्दस्य अर्थम् अत्र बोधयति। परवर्ती प्रश्नं पश्यन्तु। षष्ठप्रश्नः पूर्वम् अभवत्, सप्तमं प्रश्नम् आगच्छामः। सम्भाषणसमये उचितेन उच्चारणेन सह समुचितशब्दानां समुचितक्रमेण प्रयोगः। यदा सम्भाषणं कुर्मः तदा किं भवति, उच्चारणेन सह समुचितशब्दानां समुचितक्रमेण प्रयोगः करणीयः अस्ति एव। अतः एतादृशी व्यवस्था किम् उच्यते इति प्रश्नं करोति। सङ्केतभाषा, सम्भाषणप्रक्रिया, भाषाव्यवहारः, प्रयोग आधारितभाषा इति। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। सम्भाषणसमये उचितेन उच्चारणेन सह समुचितशब्दानां समुचितक्रमेण प्रयोगः उच्यते एव अस्माकं सम्भाषणप्रक्रिया इति। यतोहि साङ्केतिकभाषा तु नास्ति एव, यतोहि अत्र वक्तव्यमस्ति, भाषाव्यापारः अपि नास्ति एव, वदामः शृणुमः, पुनश्च प्रयोगाधारितभाषा तदपि न भवति। तत् सम्यक् उत्तरम् अस्ति। सम्भाषणसमये उचितेन उच्चारणेन सह समुचितशब्दानां समुचितप्रयोगः भवति एव सम्भाषणप्रक्रिया एव। सम्भाषणप्रक्रिया सम्भाषणस्य दक्ष कदा भवति इति वक्तुं शक्नोमि, यदा सः सम्पूर्णरूपेण परिस्थिति अनुगुणं भाषां वदति तदा एव। परवर्ती प्रश्नं पश्यामः। कथाकथनम् एकं शिक्षणीयशास्त्रीयम् उपकरणम् अस्ति, तस्य उपयोगः क्रियते। कथाकथनम् एकं किम् अस्ति, शिक्षणीयशास्त्रम् अस्ति, पुनश्च तदेकम् उपकरणरूपेण अस्ति। अस्माकं कक्षासु अपि वयं व्यवहर्तुं शक्नुमः एव। एतस्य उपयोगः कुत्र भवति एव, कथाकथनस्य उपयोगः कुत्र भवति, श्रवणगतिविधौ छात्रान् नियोजयितुं, पुनश्च छात्राणां सम्भाषणकौशलस्य विकासार्थं, भाषासाहित्यकौशलस्य विकासार्थं, कक्षायाम् अनुशासनपालनार्थं। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। भाषासाहित्यकौशलस्य विकासार्थं, भाषासाहित्यस्य कौशलं विकासनिमित्तम् एव कथाकथनम् एकं प्रक्रियारूपेण एव व्यवहारं भवति एव। भाषा अथवा सम्भाषणस्य विकासः भवतु अथवा न भवतु, किन्तु तत्र वयं कथाकथनस्य आवश्यकता किमर्थं भवति नाम, अनेन छात्राणां भाषासाहित्यकौशलस्य विकासविषये ज्ञातुं पारयामः एव। परवर्ती प्रश्नं प्रति गच्छामः। नवमः प्रश्नः अस्ति, ससन्दर्भव्याकरणं नाम किं। पुनः पुनः अभ्यासबलेन व्याकरणस्य अधिगमनं, पूर्वं रूपाणां ज्ञानम्, अनन्तरं प्रयोगः प्रति प्रवृत्तिः, स्वाभाविकभाषायाः उदाहरणेषु रूपाणां परिचयः तथा च सन्दर्भे तेषाम् अध्ययनं, व्यवस्थितसंरचनामाध्यमेन रूपाणाम् अधिगमनम्। अनेन विद्यार्थीनां क्रमशः विकासं च प्राप्नोति। समुचितविकल्पः यदस्ति भवन्तः वक्तुं शक्नुवन्ति एव। ससन्दर्भव्याकरणम् इत्युक्ते किम्,
समुचितविकल्पत्र भवति स्वाभाविकभाषायाः उदाहरणेषु रूपाणां परिचय तथा च सन्दर्भे तेषाम् अध्ययनम्। इत्युक्ते एकं पेसेज् स्वीकरोतु अथवा एकम् अनुच्छेदं स्वीकरोतु। अनुच्छेदे यत्र यत्र नाम अनुच्छेदस्य पाठनम् अभवत् इदानीं पुनश्च व्याकरणनियमान् अपि तत्र भवन्तः उपस्थापयितुम् अर्हति एव। उदाहरणरूपेण उदाहरणानि उपस्थापयितुम् अर्हति एव, न तु नियमान्। स्वाभाविकभाषायाः उदाहरणेषु इत्युक्ते सामान्यभाषा, स्वाभाविकभाषा अर्थात् सामान्यभाषा, उदाहरणेषु रूपाणां परिचयः, रूपाणां यद्यद् रूपम् अस्ति तस्य परिचयः, पुनश्च सन्दर्भे तेषाम् अध्ययनं, पुनश्च तेषां विषये सामान्यरूपेण अपि अध्ययनं। परवर्ती प्रश्नः अस्ति अधोलिखितेषु कस्य कौशलस्य विकासार्थं लेखनम् इत्यस्मिन् ग्रहणं न भवेत्। कस्य कौशलस्य विकासार्थं लेखनकौशलस्य आवश्यकता नास्ति एव। व्याख्यानसमये टिप्पणीसङ्कलनं, व्याख्यानसमये टिप्पणीसङ्कलनं, पठनसमये टिप्पणीलेखनम् अथवा सारांशलेखनं, कस्यचित् कार्यक्रमस्य कृते योजनापत्रलेखनम्। एतेषु अधस्तनेषु कुत्र लेखनस्य आवश्यकता नास्ति इति प्रश्नं करोति एव। अधस्तनेषु कुत्र लेखनस्य आवश्यकता नास्ति। कस्यचित् कार्यक्रमस्य कृते योजनापत्रलेखनं समये एव अस्माकं लेखनकौशलस्य तथा आवश्यकता न भवति एव। लेखनकौशलस्य विकासार्थं लेखन इत्यस्मिन् ग्रहणं न भवति। कौशलस्य विकासार्थं नाम योजनां करोति, कार्यक्रमस्य कृते योजनां करोति चेत् तस्मिन् क्षेत्रे लेखनकौशलस्य आवश्यकता नास्ति एव। परवर्ती प्रश्नं पश्यामः। पाठ्यपुस्तकनिर्मातारः वृत्तपत्र पत्रिकादि पुनश्च मूललेखेभ्यः पाठान् कविताः वर्णनानि समाहृत्य पाठ्यपुस्तकेषु नियोजयन्ति। किमर्थं वक्तुं शक्नुमः एव। प्रायतः बहुषु स्थानेषु यथा पुस्तकेषु वयं पश्यामः तत्र नाम यत्किमपि प्रबन्धः भवति अथवा कविता भवति तत्सर्वं पत्रिकासु अपि सङ्गृहीतः भवति एव। तत् किमर्थं तद् कुर्वन्ति इति अत्र प्रश्नं करोति एव। तेषु विश्वसनीयस्वाभाविकभाषा च विद्यते। पाठ्यपुस्तकनिर्मातुभ्यः तानि रोचन्ते। अभ्यासप्रश्नानां निर्माणे तेषाम् उपयोगिता भवति। तानि पठनार्थम् उपयोगिनी भवन्ति। समुचितविकल्पं यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति एव प्रथमविकल्पः एव। तेषु विश्वसनीयस्वाभाविक च भाषा विद्यते एव। यथा वृत्तपत्रेषु भवतु पत्रिकासु यत्किमपि सर्वं लिखितं भवति तद् किं भवति, विश्वासयोग्या स्वाभाविकी च भाषा भवति एव। सर्वेषां कृते यथा सुकरं भवेत्, सर्वे जनाः यथा पठितुं शक्नुवन्ति, एतत् सर्वं नाम दृष्ट्वा एव एतस्य निर्माणं भवति। अतः सम्यक् विकल्पः अत्र भवति एव। तेषु विश्वसनीयस्वाभाविकी च भाषा विद्यते। परवर्ती प्रश्नं पश्यन्तु। शिक्षकः एकं पाठं स्वगत्या पठति। विद्यार्थिनः समूहेषु विभज्य मुख्यबिन्दुं समादाय पाठस्य पुनः निर्माणं कुर्वन्ति। एवं विधं कार्यम् अस्ति। अत्र प्रश्नः भवति एव। शिक्षकः पाठं किं करोति, स्वगत्या पठति एव। तदुपरान्तं किं करोति, विद्यार्थिनः समूहेषु विभज्य मुख्यबिन्दून् आधार्य पाठस्य पुनः निर्माणं कर्तुं वदति। एवं विधं कार्यं किम् अस्ति, श्रुतलेख यतोहि न भवति, यतोहि श्रुतलेखे तु श्रुतलेखनं चलति अतः विकल्पः न भवति। व्याकरण अनुवाद व्याकरणश्रुतलेख, कार्यस्य पुनर्लेखनं पारस्परिकश्रुतलेख। श्रुतलेख तु न भवति एव, कार्यस्य पुनर्लेखनं शिक्षकी यत् उक्तवती तत् पुनश्च लेखनीयं वा न, तस्मै विकल्पः अस्ति व्याकरणश्रुतलेख। छात्राः कियत् श्रुतवन्तः एतत् प्रारम्भिकसमये ज्ञातव्यमेव। छात्राणां किं किम् अभवत्, किं किं छात्राः कुत्र कुत्र दोषं कुर्वन्ति एतत् सर्वं ज्ञातव्यमेव। कुत्र कः छात्रः सम्यक् रूपेण श्रुतवान् अथवा न श्रुतवान् एतत् सर्वं ध्यातव्यमेव। अतः श्रुतलेखस्य अत्र कार्यं चलति। प्रारम्भिकसमये किमस्ति, व्याकरणं स लिखति, लेखनद्वारा अपि वयं ज्ञातुं शक्नुमः तस्य व्याकरणगतदोषाः कुत्र कुत्र भवन्ति। अतः सम्यक् विकल्पः अत्र भवति एव द्वितीयविकल्पः व्याकरणश्रुतलेख इति। परवर्ती प्रश्नं प्रति पश्यामः। प्रथमभाषाविकासः साधारणतया ज्ञायते। प्रारम्भिकसमये भाषायाः विकासः कुतः भवति इति प्रश्नं करोति अथवा केन भवति इति प्रश्नः अस्ति एव। अधिगमः इति, अधिग्रहणम् इति, परिवर्धनम् इति, संज्ञानम् इति। समुचितविकल्पः यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति एव अधिग्रहणम् इति एव। यतोहि अधिग्रहणद्वारा एव किं भवति, अस्माकं भाषाग्रहणम् एव भवति एव। प्रथमभाषा नाम विकासः यदि भवति चेत् तदर्थम् आवश्यकमस्ति एव अधिग्रहणम् इत्युक्ते भाषाग्रहणमेव अस्ति एव। परिवारात् भवितुम् अर्हति, पुनश्च मित्रैः साकं वार्तालापं कृत्वा भाषाविकासः भवितुम् अर्हति एव। प्रथमभाषाविकासः साधारणतया किं भवति, अधिग्रहणमेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं पश्यामः एव। कस्यचित् शिक्षिकायाः कक्षायां छात्राणां मातृभाषाः विभिन्नाः सन्ति। स प्रत्येकं छात्रं स्वमातृभाषया परस्परम् अभिवादयितुं निर्दिशति।
प्रतिदिनं छात्राः विभिन्नभाषाणां शब्दैः सह परिचयार्थं प्रयत्नशीलाः भवन्ति। एवं शिक्षिका समाधानरूपेण एवं शिक्षिका साधनरूपेण अधोलिखितेषु कथमम् आश्रयति। संसाधनरूपेण बहुभाषावादः, बहुभाषिकता, योजनारूपेण भाषैकवादः। समुचितविकल्पं किं भवति एकवारं भवन्तः वक्तुम् अर्हन्ति एव। अत्र सम्यक् विकल्पः भवति संसाधनरूपेण बहुभाषाराप। संसाधन इत्युक्ते एकं माध्यमम् अभवत् एव, उपकरणमिति वक्तुमपि शक्नुवन्ति एव। बहुभाषावादः इत्युक्ते एकस्यां कक्षायां किं भवति, भिन्नभिन्नप्रान्ततः समागताः छात्राः सन्ति एव। यथा कश्चन तमिल्नाडुतः, कश्चन केरलतः, कश्चन ओडिशातः, कश्चन पश्चिमबङ्गतः, झारखण्डतः, भिन्नभिन्नप्रान्तेषु समागताः सन्ति। तस्मिन् स्थाने भवान् किं करोति, कक्षां पाठयति। कक्षायाः प्रारम्भात् पूर्वं भवान् किं करोति, तत्र ये छात्राः सन्ति तान् भवान् वदति भवन्तः किञ्चित् किञ्चित् समागत्य स्वमातृभाषा वदन्तु इति, अथवा तत्र स्थाने एव स्थित्वा वदन्तु इति। अभिवादयतु इत्युक्ते तत्र सुप्रभातं भवति, शुभसन्ध्या भवति, जन्मदिवसस्य अभिनन्दनानि, एतादृशानि वाक्यानि तत्र वदतु इति सः प्रेरयति एव। नाम अनेन किं भवति, काचित् ओडिया बालिका वदति एव किं भवति, केरलस्य बालिका वदति, अनेन किं भवति, तत्र एकं न बहुभाषा अध्ययनं तत्र अभवत् एव, किन्तु तत्र साधनानामपि आवश्यकं न अभवत् एव। तत् सम्यक् विकल्पः प्रथम एव अत्र वर्तते एव। परवर्ती प्रश्नं प्रति गच्छामः। विद्यार्थिभ्यः एकस्य भाषायाः परिचयार्थं कः मार्गः न समुचितः। विद्यार्थिनां भाषायाः परिचयनिमित्तं कः मार्गः न समुचितः, उचितः इति न भवति एव। भाषायाः परिचयार्थम् एकवारम् अवगच्छन्तु एव। भाषायाः परिचयार्थं कः मार्गः न समुचितः। अन्ते अनुप्रासिक कविताभिः गीतैः च शब्दैः लघुवाक्यैः च वर्णमालायाः अक्षराणां शिक्षणेन मौखिकश्राविक आदानप्रदानद्वारा एव। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। विद्यार्थिभ्यः एकस्याः भाषायाः परिचयार्थं कः मार्गः न समुचितः, तत्र सम्यक् विकल्पः भवति एव। समुचित विकल्प तृतीय भवति एव, वर्णमालायाः अक्षराणां शिक्षणेन। यतोहि पश्यन्तु प्रारम्भिकसमये किं भवति, नाम नूतनभाषा अस्ति एव, इदानीं चिन्तयतु मलयालं भाषा अस्ति एव भवतां कृते पाठनाय। इदानीं मलयालं भाषा यदि अहं गीतमेकं श्रावयामि तर्हि भवन्तः सानन्दं शृण्वन्ति एव। अतः अत्यन्तनुप्रासः कविताभिः गीतैः चेत् आवश्यकमेव अस्ति एव। तदनुरूपम् अस्ति शब्दै लघुवाक्ये एकं शब्दं वदामः अथवा लघुवाक्यं वदामः, तेनेपि ते अभिप्रेरिताः भवन्ति, अतः अयं विकल्पः न भवति। मौखिकश्राविक आदानप्रदानद्वारा उभयोः एव अत्र आगच्छति एव, मौखिकशाब्दिक आदानप्रदानमपि अत्र आगच्छति, अतः समुचितविकल्पः अत्र भवति एव। नाम द्वितीयः विकल्पः, तृतीयविकल्पः क्षम्यतां, तृतीयविकल्पः भवति वर्णमालायाः अक्षराणां शिक्षणेन एव किं भवति, वर्णमाला अथवा अक्षराणां यदि शिक्षणं वयं प्रारम्भिकसमये विद्यार्थिनां कृते कुर्मः चेत् लाभः न भवति एव। अतः समुचितविकल्पः अत्र भवति तृतीयविकल्पः एव। भाषायाः परिचयार्थं नाम साक्षात् एव वर्णमाला अथवा अक्षराणां प्रयोगं कुर्मः चेत् तेन लाभः न भवति एव। परवर्ती प्रश्नः अस्ति एव, संविधानस्य 343(2) अनुच्छेदानुसारं किम् अस्ति, सम्यक् अस्ति एव। हिंदी राजकीयभाषा अस्ति, हिंदी सहायिकी राजकीयभाषा अस्ति, आङ्ग्लभाषा राजकीयभाषा अस्ति, आङ्ग्लभाषा सहायिका राजकीयभाषा अस्ति। अत्र संविधानस्य 343 अनुच्छेदविषये सामान्यरूपेण वदामि। 343 अनुच्छेदे एव उल्लिखितः अस्ति हिंदी अस्माकं राजकीयभाषा इति। इत्युक्ते यदा संविधानस्य निर्माणं भवति तस्मिन् समये का भाषा अस्माकं देशस्य राष्ट्रभाषा भवेत् इति सर्वे चिन्तितवन्तः। तस्मिन् समये केचन उक्तवन्तः संस्कृतं भवतु इति, किन्तु तथापि जनाः तस्य विरोधं कृतवन्तः। तदुपरान्त आगच्छति हिन्दीभाषा, हिन्दीभाषायाः अपि विरोधं भवति। अतः ते सर्वे निष्पत्तिं नीतवन्तः, यथा व्याघ्रः अस्माकं राष्ट्रीयपशुः अस्ति तथैव अस्माकं राजकीयभाषा, यथा राजकीयक्रीडा भवति हकी क्रीडा, तथैव अस्माकं राजकीयभाषा भवतु हिंदी इति। अतः 343 मध्ये उल्लिखितः अस्ति। किन्तु प्रत्येकप्रान्तेषु हिन्दीभाषा तथा न प्रचलति, यथा अस्माकम् उत्तरप्रदेश, मध्यप्रदेश एतेषु स्थानेषु चलति। अतः सर्वे चिन्तितवन्तः अन्ये एकमपि भाषां स्थापयामः, तदासीत् एव आङ्ग्लभाषा एव। आङ्ग्लभाषायाः प्रयोगं तदा अभवत् एव। अतः प्रारम्भिकसमये सर्वे निष्पत्तिं नीतवन्तः, नाम 1960 पर्यन्तम् आङ्ग्लभाषा अस्माकं सहायिकी राजभाषारूपेण भवतु इति। अतः 343(2) अत्र एव उल्लिखितः अभवत् एव।
आङ्ग्लभाषा अस्माकं सहायिकी राजभाषा अस्ति इति। यदि पृच्छति चेत् भाषासन्दर्भे कुतः कियत्पर्यन्तं लिखितमस्ति तर्हि सम्यक् उत्तरं भवन्तः वक्तुम् अर्हन्ति एव। सम्यक् विकल्पः अत्र भवति एव 343 तः 351 पर्यन्तमेव उल्लिखितः अस्ति एव राजकीयभाषाणां विषये एव। इत्युक्ते हिन्दीभाषा पुनश्च सहायिकी भाषा इत्यादि विषये उल्लिखितः अस्ति एव। तत् सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। 17 प्रश्नः अस्ति। अधस्तनेषु अभिजातभाषायाः किं निष्कर्षं नास्ति? भाषायाः 15 अथवा 200 वर्ष पुरातन इतिहासः लिखितः साहित्यं च भवेत्। एतत् वर्तते एव। क्लासिकल् भाषारूपेण कति भाषाः सन्ति एकवारं ज्ञातव्यमस्ति। 6 भाषाः सन्ति। 4 द्राविडभाषाः, पुनश्च ओडिया इतोपि पुनश्च अन्ये अहमीय भाषा एवं सन्ति इति 6 भाषाः सन्ति। यथा स्मरणे न आगच्छति, किन्तु हिन्दीभाषा क्लासिकल् लाङ्ग्वेज् मध्ये न आगच्छति एव। एतद् अवगच्छन्तु एव। अभिजातभाषायाः इत्युक्ते क्लासिकल् लाङ्ग्वेज् इत्युक्ते किं निष्कर्षं नास्ति। भाषायाः 15 अथवा 200 वर्ष पुरातन इतिहासः लिखितः सत्यं स्यात् एव। एतत्तु वर्तते एव, प्रायशः नाम नियमेषु अस्ति एव। भाषायाः कानिचन प्राचीनसाहित्य इतिहासानि महाकाव्यानि भवेत् एव। एतत्तु अस्ति एव, बहुषु काव्येषु अस्ति। नाम येषां नामानि मया उक्तं तत्र तु वर्तते एव प्राचीनसाहित्य इतिहास महाकाव्यानि। भाषा अनुसूचितभाषावर्गे न भवेत्, न स्यात्। अयं विकल्पः एव अत्र उल्लिखितः यदस्ति तत्तु एव वर्तते एव। तत्र एतस्मिन् विषये नास्ति एव उल्लिखितः। भाषायाः मौलिकसाहित्यपरम्परा स्यात्, इतरभाषावर्गेभ्यः उद्धृतसाहित्यं न स्वीकुर्यात्। इत्युक्ते भाषायाः यद् मौलिकसाहित्यपरम्परा अस्ति तद् अन्यभाषातः अपि स्वीकरणीय अपि न भवेत् एव। एतदपि तत्र उल्लिखितः अस्ति, किन्तु भाषायाः अनुसूचितभाषावर्गे न भवेत् इत्यादि विषये तत्र उल्लिखितः नास्ति एव। समुचितविकल्पः अत्र भवति एव, तृतीयविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। 18 प्रश्नः अस्ति। श्रवणकौशलस्य आकलनं कर्तुं विद्यार्थिनां शक्यते। प्रतिदिनं पुनः पुनः अभ्यासद्वारा कथयः वर्णनं कृत्वा तदुपरि बोधपरकप्रश्नैः अधिकमौनवाचनार्थम् अवसरप्रदानेन छात्रान् भ्रमणार्थं बहिर्नीत्वा। पश्यामः चेत् अत्र समुचितविकल्पः अत्र भवति एव। द्वितीयविकल्पः एव। कथयः वर्णनं कुर्मः तदुपरि बोधप्रश्नः यदि पृच्छामः चेत् छात्राणाम् इच्छा अधिकं भवति एव। ते श्रवणकौशलस्य अनेनापि नाम मूल्याङ्कनमपि कर्तुं शक्नुमः एव। प्रारम्भिकसमये एकां कथा वक्तव्या, कथायाः अनन्तरं ते कथं श्रुतवन्तः कथां तस्य मापनार्थं वयं प्रश्नान् प्रष्टुं शक्नुमः एव। परवर्ती प्रश्नं प्रति पश्यामः। पठनस्य प्रारम्भिकस्थितौ शिक्षकः ध्यानं दद्यात्। भाषायाः वर्णमालायाः कण्ठस्थीकरणे, पठनस्य प्रवाहे, अक्षरध्वनीनां समन्वये, पठनस्य शुद्धतायां। प्रश्नः अस्ति पठनस्य प्रारम्भिकस्थितौ शिक्षकस्य ध्यानं भवेत् अथवा शिक्षकः तत्र ध्यानं कुत्र प्रदानं कुर्यात् शिक्षकस्य एव। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव। तृतीयविकल्पः एव। अक्षरध्वनिसमन्वये, अक्षर पुनश्च ध्वनि इतयोः समानता यथा भवेत् तत्र एव शिक्षकस्य ध्यानं भवेत् एव। पठनस्य प्रारम्भिकस्थितिः एव शिक्षकस्य कुत्र ध्यानं भवेत्, अक्षर पुनश्च ध्वनि एतयोः यथा समन्वयता भवेत् तत्र एव ध्यानं भवेत् एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्न 20तमः प्रश्नः अस्ति एव। श्रवणं पठनं चैव, श्रवणं पुनश्च पठनम् एतद्वयं किम् अस्ति एव? ग्रहणात्मककौशलम्, अभिव्यक्त्यात्मककौशलं, रुच्युत्पादनात्मककौशलं, चिन्तनकौशलं। पश्यामः चेत् मित्राणि अत्र समुचितविकल्पं भवति एव। श्रवणं पठनम् एतद्वयं कौशलम् अस्माकं भवति एव ग्रहणात्मककौशलमेव। अत्र वयं भाषां ग्रहणं कुर्मः एव। अनया नाम श्रवणद्वारा भाषा ग्रहणं भवति, पठनद्वारा अपि अस्माकं भाषा ग्रहणं भवति। अतः समुचितविकल्पः अत्र भवति ग्रहणात्मककौशलम् इति। परवर्ती प्रश्नं प्रति गच्छामः। युगलेखकानाम् आवश्यकतानुसारं शिक्षकाः प्रतिक्रियां कुर्यात्। युगलेखकानाम् आवश्यकतानुसारं शिक्षकः कीदृशं प्रतिक्रियां करणीयं? तैः कृतानां व्याकरणगतत्रुटीनां विषयप्रतिपुष्टिं च दत्त्वा तैः सम्यक् कार्यं कृतम् इति प्रशंसां कृत्वा तेषां कृतिभ्यः उद्धरणं विशिष्टटिप्पणीं च दत्त्वा त्रुटीनाम् उपेक्षां कर्तुं निर्दिश्य कक्षायां तेषाम् उत्तमलेखनार्थं सम्माननं कृत्वा। समुचितं विकल्पं यद् भवति तद् भवन्तः वक्तुम् अर्हन्ति एव। युवलेखकानाम् आवश्यकतानुसारं शिक्षिका किं कर्तुम् अर्हति एव? इत्युक्ते एका शिक्षिका अस्ति, एकः छात्रः केचन किं कृतं बहु सम्यक् रूपेण बहु किमपि लिखितवन्तः। इदानीं तेषां प्रतिपुष्टि कथं शिक्षिका दास्यति एव।
सम्यक् विकल्पत्र भवति एव तैः सम्यक् कार्यं कृतम् इति प्रशंसां कुर्मः तेषां कृतिभ्यः उद्धरणं विशिष्टटिप्पणीद्वारा यदि दद्मः चेत् तेन किं भवति छात्राणाम् अधिकं ते किञ्चित् प्रेरणां प्राप्नुवन्ति इतोपि कार्यं कर्तुम् अर्हन्ति एव सम्यक् कार्यं कृतवान् इति प्रशंसां कुर्मः पुनश्च विशिष्टं टिप्पणीं च अपि दद्मः एव एतादृशं कार्यं सर्जनात्मककौशलस्य विकासमपि करोति परवर्ती प्रश्नं प्रति गच्छामः एव अधस्तनेषु किं भाषा अधिगमयोः मूलभूतं पार्थक्यं वर्तते भाषा अधिग्रहण अधिगमयोः मध्ये किं मूलभूतपार्थक्यम् अस्ति एव प्रवाहः शुद्धता च भाषायाः सार्मुख्यं शुद्धता वेगश्च वेगः उच्चारणं च समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव अत्र प्रश्नं करोति एव अधस्तनेषु भाषा अधिग्रहण इत्युक्ते ग्रहणम् अधिगम इत्युक्ते अवबोधः इति एतयोः मध्ये किं पार्थक्यम् अस्ति पश्यामः चेत् अत्र समुचितविकल्पः अत्र भवति एव भाषायाः सामुख्यम् इति भाषायाः मुख्यम् उद्देश्यं किम् अस्ति तदेव अत्र भवति एव परवर्ती प्रश्नं प्रति गच्छामः मातृभाषायाः संसाधनरूपेण प्रयोगदृष्ट्या अधोलिखितेषु का उक्तिः न समीचीना मातृभाषायाः संसाधनरूपेण प्रयोगदृष्ट्या अधोलिखितेषु का उक्तिः न समीचीना एषा बालानाम् अधिगमे चिन्तने सम्प्रेषणे च साहाय्यं करोति सत्यमस्ति मातृभाषा सहायतां करोति तेषाम् अर्थबोधप्रक्रियायां मातृभाषा गुणात्मकभूमिकां निर्वहति अथवा शिक्षणविधीनां विस्तारार्थं मातृभाषा साहाय्यं करोति एतदपि सम्यक् वर्तते द्वितीयभाषायाः उपेक्षां कृत्वा मातृभाषा साहाय्यं करोति न चतुर्थविकल्पः न भवति अतः सम्यक् उत्तरम् अत्र चतुर्थ एव भवति अत्र प्रश्नं करोति मातृभाषायाः संसाधनरूपेण प्रयोगदृष्ट्या अधोलिखितेषु का उक्तिः न समीचीना मातृभाषा छात्राणाम् अधिगमे चिन्तने सहायतां करोति सत्यं वर्तते मातृभाषा किं करोति अर्थबोधनार्थमपि मातृभाषा गुणात्मकसहायतां करोति सत्यं वर्तते शिक्षणविधीनां विस्तारार्थं मातृभाषा सहायतां करोति एतदपि सम्यक् वर्तते परवर्ती विकल्पः अस्ति द्वितीयभाषायाः उपेक्षां करोति कर्तुं मातृभाषा सहायतां करोति अन्यभाषां किञ्चित् उपेक्षां कर्तुं परित्यक्तुं मातृभाषा सहायतां करोति न अयं विकल्पः न भवति अतः सम्यक् विकल्पः अत्र चतुर्थ एव अत्र भवति उत्तरं परवर्ती प्रश्नं प्रति गच्छामः प्रारम्भिकस्तरे बालाय भाषाविकासार्थं सर्वतो महत्त्वपूर्ण अंशः अस्ति व्याकरणस्य ज्ञानं भाषासमृद्धं वातावरणं भाषायाः पाठ्यपुस्तकं बालस्य आकलनं समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव नाम प्राथमिकस्तरे बालस्य भाषाविकासार्थं सर्वतो महत्त्वपूर्ण किम् अस्ति इति व्याकरणस्य ज्ञानं भाषासमृद्धवातावरणं भाषायाः पाठ्यपुस्तकं बालस्य आकलनं सम्यक् विकल्पः अत्र भवति एवं प्राथमिकस्तरे भाषाविकासार्थं सर्वतो महत्त्वपूर्णम् अस्ति भाषासमृद्धवातावरणं यदि भाषासमृद्धवातावरणम् अस्ति चेत् तेन छात्राणां विकासभाषा भवति निश्चयेन यथा तत्र शब्दानां प्रयोगः कथं करणीयं कीदृशं करणीयं भाषा तदर्थं परिवेश वातावरण परिवारे सर्वे नाम वार्तालापं तया भाषया कुर्यात् एव विद्यालये अपि तथैव भवति चेत् छात्रः अग्रिमकाले अपि तस्य भाषायाः प्रयोगं करोति यथा समाजे वयं पश्यामः बहवः छात्राः आङ्ग्लविद्यालये पठन्ति किन्तु आङ्ग्लभाषया व्यवहारं कर्तुं न शक्नुवन्ति कारणं किम् अस्ति वातावरणमेव नास्ति परवर्ती प्रश्नं प्रति गच्छामः पञ्चविंशतिः प्रश्नः अस्ति पत्राधानम् इत्युक्ते पोर्ट्फोलियो एकस्य उदाहरणम् अस्ति स्वस्य आकलनस्य शिक्षकाकलनस्य उभयं स्वतः आकलनस्य शिक्षकाकलनस्य च राज्य बोर्ड द्वारा आकलनस्य अत्र प्रश्नं करोति पोर्ट्फोलियो इत्युक्ते किम् अस्ति इति अत्र सम्यक् उत्तरं भवति उभयं स्वतः आकलनस्य पुनश्च शिक्षकस्य आकलनस्य च एव अत्र छात्रस्य आकलनं भवति शिक्षकस्य अपि आकलनमपि भवति एव समुचितविकल्पः अत्र भवति तृतीयविकल्पः एव परवर्ती प्रश्नं प्रति गच्छामः एव परवर्ती प्रश्नः अस्ति एव षड्विंशति पूर्वं चर्चां कृतवन्तः सम्भाषणकौशलस्य गतिविधेः आकलनसमये अधोलिखितेषु किं न आवश्यकं सम्भाषणकौशलस्य गतिविधीनाम् आकलनसमये किं न आवश्यकम् अस्ति एव ध्वनीनां शब्दानाम् उच्चारणं सन्दर्भे आगतानां शब्दानाम् उचितरूपाणां प्रयोगः शब्दकोशस्य प्रयोगः भाषणे स्पष्टता पश्यामः चेत् अत्र प्रश्नं करोति सम्भाषणकौशलस्य आकलननिमित्तं किं न आवश्यकं सम्भाषणकौशलस्य आकलनं कर्तुम् इच्छामः तदर्थं किं न करणीयं ध्वनीनां पुनश्च शब्दानाम् उच्चारणं कथम् अस्ति तत् ज्ञातव्यमेव अतः एतद् आवश्यकम् अस्ति सन्दर्भे आगतानां शब्दानाम् उचितरूपाणां प्रयोगं भवति अथवा न भवति तदपि ज्ञातव्यम् अस्ति किन्तु सम्भाषणकौशलस्य आकलनसमये शब्दकोशस्य च प्रयोगं करोति इत्युक्ते डिक्षनरी इत्यस्य प्रयोगं करोति वा एतत् अस्माकं ध्यानं दातव्यम् अतः समुचितविकल्पः अत्र एतदेव वर्तते एव भाषणे स्पष्टता अपि द्रष्टव्या एव
सम्भाषणकौशलस्य गतिविधीनाम् आकलनसमये शब्दकोशस्य उपयोगः न करणीयः एव। यदि शब्दकोशस्य उपयोगः करोति चेत् सः तथा ज्ञानी इति अथवा तस्य सम्भाषणं तथा अस्ति इति नास्ति इति वक्तुं शक्नुमः एव। परवर्ती प्रश्नमस्ति, भाषायाः अक्षरध्वनिसम्बन्धस्थापनद्वारा पठनस्य अध्यापनम् अस्ति। प्रत्यक्षविधि, शाब्दिकविधि, समग्रभाषाविधि, आंशिकभाषाविधि। पश्यामः चेत् अत्र समुचितविकल्पः भवति भाषायाः अक्षरध्वनिसम्बन्धस्थापनम् इत्युक्ते अक्षर पुनश्च ध्वनि एतयोः सम्बन्धं संस्थाप्य पाठनं किमस्ति एव सम्यक् विकल्प फोनिक मेथड अथवा शाब्दिक विधि। यथा वयम् अनेकेषु स्थानेषु पश्यामः एव क इति एव आङ्ग्लभाषे बहिः नाम विदेशे पाठयन्ति, तत्र अधोभागे ते लिखन्ति एव क इति, पुनश्च ख इति पाठयन्ति, ख इति अक्षरः अस्ति, अक्षरेण सह ख एतद् एव स्थापयन्ति एव। एतद् किमस्ति एव फोनिक मेथड, यत् संस्कृतभाषा उच्यते एव शाब्दिक विधि इति। परवर्ती प्रश्नं प्रति गच्छामः, पाठ्यपुस्तकात् बहिर्गमनम् इत्युक्ते किमेव? पाठ्यपुस्तकं पूरकपाठनसामग्रीणां प्रबन्धनं, पाठ्यपुस्तकस्य उपेक्षां कृत्वा ततः बहिर्गमनं, पाठ्यपुस्तककेन्द्रितज्ञानं, पाठ्यपुस्तकात् बहिर्गमनं कृत्वा छात्राणां भारम् अधिकं वर्धयेत्। पाठ्यपुस्तकात् बहिर्किञ्चित् गमनस्य कः अभिप्रायः अत्र पृच्छति एव। समुचितविकल्पं पश्यामः चेत् तत्र भवति एव प्रथमविकल्पे पाठ्यपुस्तकं पूरकं पाठकसामग्रीणां प्रबन्धनम् अतिरिच्य इत्युक्ते नाम यानि पाठ्यसहायकसामग्र्यः सन्ति खलु, सहायक उपकरणानि सन्ति, तेषाम् उपस्थापनम् एव पाठ्यपुस्तकं पूरकं पाठनसामग्रीणां प्रबन्धनमेव। एतद् भवति एव पाठ्यपुस्तकात् बहिर्गमनम् इत्युक्ते पाठ्यपुस्तके ये विषयाः सन्ति इत्युक्ते कोणार्कविषये इदानीं पाठ्यपुस्तके अस्ति। कोणार्कविषये सामान्यरूपेण वक्तव्यं, किञ्चित् अग्रेपि वक्तव्यमेव। कोणार्कं नाम किं, कोणार्कस्य निर्माणं कः अकरोत्, इदानीं कोणार्कस्य स्थितिः का, एतादृशं किम् अस्ति नाम अनेन छात्राणाम् अधिकं ज्ञानं वर्धति एव। समुचितविकल्पः अत्र प्रथमः एव भवति एव। परवर्ती प्रश्नः अस्ति, शिक्षकः तृतीयकक्षायाः विद्यार्थिनम् एकम् आभारकं निर्मातुं निर्देशं ददाति। विद्यार्थी निर्देशस्य पालनं करोति। भाषाकक्षायाम् एवं विधा गतिविधः साहाय्यं करिष्यति। लेखनकौशलस्य विकासे, सम्भाषणकौशलस्य विकासे, सम्भाषणकौशलस्य विकासे, तेषां सृजनात्मककौशलस्य विकासे। समीचीनम् उत्तरम् अत्र किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। अत्र तु विकल्पद्वयं कदाचित् भवितुम् अर्हति। सम्यक् विकल्पः अस्ति तु अधिकाधिकविकल्पः अस्ति, तेषां सृजनात्मककौशलस्य विकासं भवति। छात्राः आवर्कं निर्माणं कुर्वन्ति, अनेन छात्राणां किम् अभवत् एव एन्वलप् इत्यस्य निर्माणं, सृजनात्मककौशलस्य निर्माणम् अभवत् एव। छात्राः द्वितीय किमर्थं श्रवणकौशलस्य विकासं भवितुम् अर्हति। छात्राः कथं श्रुतवन्तः, कथं निर्माणं कुर्वन्ति तदपि सः तत्र परीक्षणं करोति, किन्तु अधिकाधिकः सम्यक् भवति एव तेषां सृजनात्मककौशलस्य विकासः भवति इति। एते केचन एव अद्यतनप्रश्नाः आसन्, येषां सन्दर्भे चर्चां कृतवन्तः। पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।